अथ द्वादशोऽध्यायः। देव्युवाच येभिस्तवैश्च मान्नित्यम् स्तोष्यते यः समाहितः तस्याहम् सकलाम् बाधाम् शमयिष्याम्यसंशयम् मधुकैटपनाशम् च महिषासुरघातनम् कीर्तयिष्यन्ति ये तद्वद्वथम् शुम्भनिशुम्भयोः अष्टम्याम् च चतुर्दश्याम् नवम्याम् चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम् न तेषाम् दुष्कृतम् किञ्चित् दुष्कृतोत्थानचापदः भविष्यति न दारिद्र्यम् न चैवेष्टवियोजनम् शत्रुतो न भयम् तस्य दस्युतो वा न राजतः न शस्त्रानलतो योगात् कदाचित् सम्भविष्यति तस्मान्ममैतम् माहात्म्यम् पठितव्यम् समाहितैः श्रोतव्यम् च सदा भक्त्या परम् स्वस्त्ययनम् महत् उपसर्गानशेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातम् माहात्म्यम् शमयेन्मम यत्रैतत्पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यम् तत्र मे स्थितम् बलिप्रदाने पूजायामग्निकार्ये महोत्सवे सर्वम् ममैकम् माहात्म्यमुच्चार्यम् श्राव्यमेव च जानता जानता वापि बलिपूजाम् यथा कृताम् प्रतीक्षिष्याम्यहम् प्रीत्या वह्निहोमम् तथा कृतम् शरत्काले महापूजा क्रियते या च वार्षिकी तस्याम् ममैकम् माहात्म्यम् श्रुत्वा भक्तिसमन्वितः सर्वा बाधा विनिर्मुक्तो धनधान्यसमन्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैकम् माहात्म्यम् तथा चोत्पत्तयः शुभाः पराक्रमम् च युद्धेषु जायते निर्भयः पुमान् रिपवः संक्षयम् याति कल्याणम् चोपपद्यते नन्दते च कुलम् पुंसाम् माहात्म्यम् मम शृण्वताम् शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यम् शृणुयान्मम उपसर्गाश्रमय्यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नम् च नृभिर्दृष्टम् सुस्वप्नमुपजायते बालग्रहाभिभूतानाम् बालानाम् शान्तिकारकम् सङ्घातभेदे च नृणाम् मैत्रीकरणमुत्तमम् दुर्वृत्तानामशेषाणाम् बलहानिकरम् परम् रक्षोभूतपिशाचानाम् पठनादेव नाशनम् सर्वम् ममैकम् माहात्म्यम् मम सन्निधिकारकम् पशुपुष्पार्घ्यधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणाम् भोजनैर्होमैः प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण